एकादशमुख हनुमत्कवचं लोपामुद्रोवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदोरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमहच्चतुराननभाषितं कवचं कामदं दिव्यं सर्वक्षोनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्दनऋषिः स्मृतः प्रसन्नात्मा हनुमांश्च देवतात्र प्रकीर्तिता छन्दोनुष्टुप समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थ जप एव मुदीरयेत ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयने पातु मां वानरेश्वरः क्षं बीजरूपि कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कंठ मे पातु चक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वबीजकीर्तितः पातु बाहु मे चाञ्जनीसुतः ह्रं बीजं राक्षसेन्द्रस्य दर्पः चोदारम ह्रं सौं बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवारिधिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः अपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मामाग्नेयां क्षत्रियान्तकृत दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात्खवक्रो हरीश्वरः वायव्यां भैरवमुख कौबर्यां पातु मां सदा क्रोडास्यः पातु मां नित्य ईशान्यां रुद्ररूपधृक् ऊर्ध्वहयाननः पातु त्वधः शेषमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपी महाभुजः इत्येवं रामदूतस्य कवचं प्रपठेत्स्तदा एकादशमुखस्यैव गौप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्रं शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एकत्कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते 40 सहस्राणि पठेच्छुद्वात्मना नरः एकावारं पठेन्नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव
मावर्तनजपात् सुधिः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरतमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्ता वचनं महर्षिस्तूष्णी बभुवेन्दुमुखीं निरीक्ष्य संहृष्टिचित्तापि तदा तदीयपादौ ननामीति मुदा स्वभूर्तुहा इत्यगस्त्य संहिताया एकादशमुख हनुमत्कवचं सम्पूर्णम्।